सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। पूर्वं कश्चन वृद्धः वसति स्म। तस्य उभौ पुत्रौ। वृद्धस्य विशाला कृषिभूमिः आसीत्। प्रतिदिनं श्रमं कुर्वन् सः पुत्राभ्यां सह सुखेन जीवति स्म। अथ कदाचित् सः नितराम् अस्वस्थः जातः। सः ज्ञातवान् यत् इतः परम् अहम् अधिककालं न जीविष्यामि इति। तस्य उभौ पुत्रौ। तयोः पुत्रयोः एकः अलसः, अपरः च श्रमजीवी। पुत्रयोः एतं स्वभावं ज्ञातवान् वृद्धः अचिन्तयत्, मम मरणस्य अनन्तरम् एतयोः कलहः न भवेत्। अतः मरणात् पूर्वम् एव गृहक्षेत्रादीनां विभागः वरम्। एतयोः जीवनं भाविनिकाले उत्तमं भवेत् इति। अतः सः क्षेत्रस्य विभागम् अकरोत्। स च विभागक्रमः पुत्रयोः सन्तोषाय जातः। अतः वृद्धः तौ स्वसमीपम् आहूय जीवनं कथं भवेत् इत्येतं विषयम् अधिकृत्य यथाशक्ति बोधनं कृतवान्। छायायां चैव गन्तव्यम्, आगन्तव्यं तथैव च। मिष्टान्नं भक्षयेन्नित्यं, ततो लक्ष्मीकृपा भवेत् इत्येतं श्लोकं बोधयित्वा एतस्य अर्थम् अवगत्य तदनुगुणं जीवनं क्रियताम् इति उक्त्वा अचिरात् एव प्राणैः वियुक्तः अभवत्। पितुः विरहं प्राप्तवन्तौ तौ उभौ अपि सहोदरौ किंकर्तव्यमुक्तामूढौ सन्तौ कानिचन दिनानि यापितवन्तौ। विना कार्यं स्थातुं न शक्यते खलु। अतः तौ पित्रा विभज्य दत्ते क्षेत्रे कृषिम् आरब्धवन्तौ। प्रथमः पुत्रः अलसः। सः अचिन्तयत्, छायाया गन्तव्यम्, आगन्तव्यं च इति पित्रा उपदिष्टम् अस्ति। अतः मया आतपे श्रमः सर्वथा न करणीयः इति। अनन्तरं सः कृषिकार्यं कर्मकराधीनं कृतवान्। क्षेत्रं प्रति गमनागमनसमये छाया भवेत् खलु। अतः गृहात् क्षेत्रपर्यन्तं तेन पितानः कारितः। गृहे प्रतिदिनं मधुरभक्ष्याणि खादित्वा सुखेन निद्रां करोति स्म सः। सूर्यास्तानन्तरम् एव उत्थाय ग्रामे व्यर्थतया अटति स्म। गच्छता कालेन तस्य विवाहः अपि जातः। अनन्तरम् अपि सः कृषिविषये अवधानं न दत्तवान्। तस्मात् अल्पे एव काले निर्धनता प्राप्ता तेन। पितुः उपदेशानुगुणम् एव व्यवहृतं चेदपि मया दरिद्रलक्ष्म्याः कृपा प्राप्ता, न तु धनलक्ष्म्याः इति चिन्तयन् खेदम् अनुभूतवान् सः। द्वितीयः तु श्रमजीवी। सः अचिन्तयत्, छायायां गन्तव्यम्, आगन्तव्यं च इत्यस्य अर्थः सूर्योदयात् पूर्वं कृषिक्षेत्रं गत्वा सायं सूर्यास्तानन्तरम् एव गृहं प्रति आगन्तव्यम् इति। प्रतिदिनं मिष्टान्नं भक्षीयम् इत्यस्य तात्पर्यं श्रमं कृत्वा भोक्तव्यम् इति। श्रमानन्तरं सेवितम् अन्नं मिष्टं भवति एव इति। एतदनुगुणम् एव सः जीवनम् आरब्धवान्। तस्मात् तेन अल्पे एव काले प्रभूतं धनं प्राप्तं। गुणवती पत्नी परिणीता तेन। तस्य दारिद्र्यम् अपगतं। लक्ष्म्याः कृपा तेन प्राप्ता। पित्रा बोधिता नीतिः एका एव। उभौ अपि पुत्रौ स्वमत्यनुगुणं तस्य अर्थम् अवगतवन्तौ। तदनुगुणम् एव फलं प्राप्तं ताभ्याम्। यः उत्तमं चिन्तनं करोति सः उत्तममेव फलं प्राप्नोति।